गोविन्दवन्दिते त्रिलोकशोकहारिणी प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनी ब्रजेन्द्रभानुनन्दिनी ब्रजेन्द्रसूनुसङ्गते कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालबालपल्लवप्रभारुणाङ्घ्रिकोमले वरभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुमां शवे भ्रमं समभ्रमं दृगन्तबाणपातनैः निरन्तरं वशीकृतप्रतीतनन्दनन्दने कदा करिष्यसि मां कृपाकटाक्षभाजनम् तडित्सुवर्णचम्पकप्रदीप्तगौरविग्रहे मुखप्रभा प्रशस्तकोटिशारदेन्दुमण्डले विचित्रचित्तसञ्चरच्चकोरशावलोचने कदा करिष्यसि मां कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अशेषहावभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भिकुम्भसुस्तने प्रशस्तमन्दहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मृडालवालवल्लरी तरङ्गरङ्गदोर्लते लताग्रलास्यलोलनीललोचनावलोकने ललल्लुलल्मिलन्मनोज्ञमुग्धमोहिनाश्रिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् सुवर्णमल्लिकाञ्चित्रिरेखकम्बुकण्ठगे त्रिसूत्रमङ्गली गुणा त्रिरत्नदीप्तदीधिते सलोलनीलकुन्तलप्रसूनगुच्छगुम्फिते कदा करिष्यसि मां कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेखलागुणे प्रशस्तरत्नकिङ्किणी कपालमध्यमञ्जुले करीन्द्रशुण्डदण्डिका वरोहशोभगोरुके कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनेकमन्त्रनादमञ्जनूपुरारवस्खलत् समाजराजहंसवंशनिकोणातिगौरवे विलोलहेमवल्लरी विडम्बचारुचङ्क्रमे कदा करिष्यसि मां कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजापुलोमजाविरिञ्चजावरप्रदे अपारसिद्धिरिद्धिदिग्धसत्पदाङ्गुलीनखे कदा करिष्यसि मां कृपाकटाक्षभाजनम् मखेश्वरी क्रियेश्वरी स्वधेश्वरी सुरेश्वरी त्रिदेवभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी
ब्रजेश्वरी ब्रजाधिपे श्रीराधिके नमोऽस्तुते। इति ममद्भुतं स्तवं निशम्य भानुनन्दिनी करोतु सन्ततं जनं कृपाकटाक्षभाजनम्। भवेत्तदैव सञ्चिता त्रिरूपकर्मनाशनम् लभेत्तदा ब्रजेन्द्रसूनुमण्डलप्रवेशनम्। राकायां च शिताष्टम्यां दशम्यां च विशुद्धधीः एकादश्यां त्रयोदश्यां यः पठेत् साधकः सुधीः। यं यं कामयते कामं तं तं प्राप्नोति साधकः। राधाकृपा कटाक्षेण भक्तिः स्यात् प्रेमलक्षणा। उरुदग्ने नाभिदग्ने हृदग्ने कण्ठदग्नके राधाकुण्डलजले स्थिता यः पठेत् साधकः शतम्। तस्य सर्वार्थसिद्धिं स्यात् वाक्यसामर्थ्यं तथा लभेत्। ऐश्वर्यं च लभेत् साक्षात् सा पश्यति राधिकाम्। तेन सा तत्क्षणा देवा तुष्टा दत्ते महारवम्। येन पश्यन्ति नेत्राभ्यां ततः प्रियं श्यामसुन्दरम्। नित्यलीलाप्रवेशं च ददाति श्रीव्रजाधिपः। अतः परतरं प्रार्थ्यं वैष्णवस्य न विद्यते। ॐ